श्रीपरमेश्वरप्रीत्यर्थम् अग्निकार्यं समिधाधानं करिष्ये। ॐ अग्निं व्रतपतिमावाहयामि स्थापयामि पूजयामि। ॐ अग्निं व्रतपतिमावाहयामि स्थापयामि पूजयामि। ॐ अग्निं व्रतपतिमावाहयामि स्थापयामि पूजयामि। अग्निं प्रज्वलितं वन्दे जातवेदो हुताशनं सुवर्णवर्णममलं ज्वलन्तं विश्वतोमुखम् परित्वाग्ने परिमृजाम्यायुषा च धनेन च।